गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडवाध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं शेत्रक पद्धव श्लोकम् ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् అన్ని ప్రకాశవంతమైన వాటిల్లో ప్రకాశానికి మూలము ఆయనే మరియు ఆయన అజ్ఞానము చీకటికి పరమాతీతుడు జ్ఞానము ఆయనే జ్ఞాన విషయము ఆయనే మరియు జ్ఞాన లక్ష్యము ఆయనే ఆయన సమస్త ప్రాణుల హృదయములలో స్థితుడై ఉంటాడు त ज्योति ज्योतिषमी त्योति ज्योतिषमित ज्योति तमस तमस परर मुच्यसे परुच्यसे तमस परर मुच्य तमस परर मुच्य ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्ञानम् ज्ञानम् ज्ञेयम् ज्ञेयम् ज्ञानगम्यम् ज्ञानगम्यम् ज्ञानं ज्ञेयम् ज्ञानगम्यम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि हृदि सर्वस्य सर्वस्य विष्ठितं विष्ठितम् हृदि सर्वस्य विष्ठितं हृदि सर्वस्य विष्ठितं ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि ज्योतिषामपि तज्योतिः तज्योतिः ज्योतिषामपि तज्योतिः ज्योतिषामपि तज्योतिः तमसः तमसः Paramuchiate, Paramuchiate, Tamas Paramuchyate, Paramuchiate, Tamas of Paramuchiate, Jyoti Shama Pita Jyotis, Tamas Paramuchiate, Jyoti Shama Pita ज्ञानं ज्ञानं ज्ञेयम् ज्ञेयम् ज्ञानगम्यम् ज्ञानगम्यम् ज्ञानं ज्ञेयं ज्ञानगम्यम् ज्ञानं ज्ञेयम् ज्ञानगम्यम् हृदि हृदि सर्वस्य सर्वस्य विष्ठितम् विष्ठितम् हृदि सर्वस्य विष्ठितम् हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयम् ज्ञानगं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि ज्योति तत् ज्योतिषामपि तत् ज्योतिः तमसः परमुच्यते तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तत् ज्योतिः ज्योतिषामपि तत् ज्योतिः तमसः परमुच्यते तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं ज्ञानं ज्ञेयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् हृदि सर्वस्याभिष्ठितम् सर्वस्या ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्योतिषामपि तद् तमसः परमुच्यते ज्ञानं न्येयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् ज्ञानं न्येयं ज्ञानगम्यम् हृदि सर्वस्यविष्ठितम् ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्ञानं न्येयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यम् हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तद् ज्योतिः तमसः परमुच्यते ज्ञानं न्येयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्योतिः तमसः परमुच्यते ज्ञानं न्येयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य सर्वस्यविष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्योतिषामपि तद् परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य सर्वस्यविष्ठितम् ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य ज्योतिषामपि परमुच्यते ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तत् परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य ज्योतिषामपि तद् परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् ज्योतिषामपि तत् ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य ज्योतिषामपि तद् परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्

ज्योतिषामपि तद् ज्योति परमुच्यते ज्ञानम् ज्ञेयम् ज्ञानगम्यम् हृदि सर्वस्य अविष्ठितम् सर्वम् श्रीकृष्णर्पणमस्तु